अव्यक्तं शाश्वतं विष्णुम् अनन्तमजमव्ययम् नारायणं सदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोत्तरं देवं भूधरं भुवनेश्वरं वेदारं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवासनं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं वपोद्भवं श्रीहरिं श्रीधरं शीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशसोदनं वारिणिं वरदं विष्णुम् आनन्दं वासुदेवनं हिरण्यरेतसंदीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतमसङ्काशं सूर्यायुधसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं रूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं गूढस्थमक्षरं ज्ञानमन्मथपरं योगीशं योगनिष्ठातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां मध्ये भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यपठेदाय सर्वैर्वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायण सहस्राणि कन्यादानशतानि च गवां लक्ष्मसहस्राणि मुक्तिभागी भवेत् नरः अश्वमेधायुधं पुण्यं पदं प्राप्नोति मानवः। श्रीविष्णुपुराणे श्रीकृष्णाष्टोत्तरशतनामावली।